तम वचमी सत्यम वचमी अवतम अववक्तारामवधूतारामवदातारामवानुचानमैशिष्याम पश्चातात् अपुरस्तादपूतरातादवदक्षिणातादवजूधरातादवधराताशर्वतूम पायि पायि शमन्तातो त्वं वाङ्मया चिन्मयः त्वं सच्चिदानन्ददेयसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्योजायते सर्वं जगदिदं तत्योतिष्ठते सर्वं जगदिदं त्वयि लयमीष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाग्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधार तृतीयात्मा त्वं योगिनो ध्यान्ति नित्यं त्वं ब्रह्म त्वं विष्णु त्वं रुद्रास्त्वम् इन्द्रास्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यास्त्वं चन्द्रमा त्वं भूर्भुवः स्वरों ॐ गणादिपूर्वोच्चारि वर्णादि तदनन्तरः वरदरः तारेण रुद्रं मधुरूपं गगारः पूर्वरूपम् आकारो मध्यमरूपानु